लक्ष्मी सर्वाणे तो नमो नमः दुर्गाय दुर्वार साराय सुरखाने ख्याते तथा कृष्णाय धूम्राय संतताति सौम्य अतिरोद्राय नतास्ताय नमो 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 देवी कृतो नमो नमः या देवी सर्वभूतेषु विष्णुमायति साब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतना विद्यते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शुद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण